तस्मिन् भूदेवीम् एवं नीलादेवीं च आवाह्य ॐ भूं भूम्यै नमः ॐ नीं नीलायै नमः इति नीलादेव्यौ आवाह्य ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीला प्रचोदयात् पश्चिमदिग्भागे चामरद्वयं संस्थाप्य तस्मिन् वैनतेयमावाहयामि ॐ गं गरुडाय नमः इति गरुडमावाह्य ॐ तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात् ततः वायव्यदिग्भागे छत्रं संस्थाप्य तस्मिन् अनन्तमावाहयामि ॐ अनन्ताय नमः इति अनन्तमावाह्य ततः उत्तरदिग्भागे राजखड्गं संस्थाप्य तस्मिन् श्रीसुदर्शनमावाहयामि ॐ नयश्चक्राय विद्महे सहस्रज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात् ऐशान्यदिग्भागे मुक्ताहाराणि संस्थाप्य तस्मिन् चन्द्रमावाहयामि ॐ चं चन्द्राय नमः इति चन्द्रमावाह्य ॐ आप्याय